श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पितरिथं प्रवृत्ते तदनुशासने वर्तमान आग्निध्रो जम्बूद्वीपौकसः प्रजा औरसवद्धर्मा वेक्षमाणः पर्यगोपायते। स च कदाचित् पितृलोककामः सुरवरवनिता क्रीडाजलद्रोण्यां भगवन्तं विश्वसृजां पतिम् आभृतपरिचर्योपकरण आत्मैकाग्र्येण तपस्व्याराधयां बभूव। तदुपलभ्य भगवानादिपुरुषः सदसि गायन्तीं पूर्वचित्तिं नामाप्सरसम् अभियापयामास। सा च तदाश्रमोपवनमतिरमणीयं विविधनिबिडविटपि विटपनिकरसंसृष्टपुरटरतारूढस्थलविहङ्गममिथुनैः प्रोच्यमानश्रुतिभिः प्रतिबोध्यमान सलिलकुक्कुटकारण्डवकलहंसादिभिः विचित्रमुपकूजितामलजलाशयकमलाकरमुपबभ्राम। तस्याः सुललितगमनपदविन्यासगतिविलासायाश्चानुपदं खनखनायमानरुचिरचरणाभरणस्वनमुपाकर्ण्य नरदेवकुमारः समाधियोगेन आमीलितनयननलिनमुकुलयुगलमीषद्विकचय्यव्यचष्ट। तामेव विदूरे मधुकरीमिव सुमनस उपजिघ्रन्तीं दिविजमनुजमनोनयनाह्लाददुघैः गतिविहारव्रीडा विनयावलोकसुस्वराक्षरावयवैः मनसि नृणां कुसुमायुधस्य विदधतीं विवरं निजमुखविगलितामृतासवसहासभाषणामोद मदान्धमधुकरनिकरोपरोधेन द्रुतपदविन्यासेन बल्गुस्पन्दनस्तनकलशकबरभाररशनां देवीं तदवलोकनेन विवृतावसरस्य भगवतो मकरध्वजस्य वशमुपनीतो जडवदिति होवाच। का त्वं चिकीर्षसि च किं मुनिवर्यशैले मायासि कापि भगवत्परदेवतायाः विद्ये बिभर्षि धनुषि सुहृदात्मनोऽर्थे किं वा मृगान् मृगयसे विपिने प्रमत्ताने बाणाविमो भगवतः शतपत्रपत्रौ शान्तावपुङ्खरुचिरावतितिग्मदन्तो कस्मै युयुङ्क्षसि वने विचरन्न विद्मः क्षेमाय नो जडधियां तव विक्रमोऽस्तु। शिष्या इमे भगवतः परितः पठन्ति गायन्ति सामसरहस्यमजस्रमीशं युष्मच्छिखा विलुलिताः सुमनोभिवृष्टिः सर्वे भजन् ऋषिगणा इव वेदशाखाः वाचं परं चरणपञ्जरितित्तिरीणां ब्रह्मण्यरूपमुखरां शृणवाम तुभ्यं लब्धा कदम्बरुचिरङ्कविटङ्कबिम्बे यस्यामलातपरिधिः क्वच वल्कलं ते किं सम्भृतं रुचिरयोर्द्विजशृङ्गयोस्ते मध्ये कृशो वहसि यत्र दृशिश्रिता मे पङ्कोरुणः ईदृगे येनाश्रमं सुभगमे सुरभीकरोषि लोकं प्रदर्शय सुहृत्तमतावकं मे यत्रत्य इत्थमुरसा वयवावपूर्वो अस्मद्विधस्य मन उन्नयनो बिभर्ति बह्वद्भुतं सरसराससुधादिवक्त्रे कावात्मवृत्तिरदनाद्धविरङ्गवाति विष्णोः कलास्य निमिषोन्मकरौ च कर्णौ उद्विग्नमीनयुगलं द्विजपङ्क्तिशोचिः आसन्नभृङ्गनिकरं सर इन्मुखं ते योऽसौ त्वया करसरोजहतः पतङ्गो दिक्षु भ्रमन् भ्रमत एजयते क्षिणी मे मुक्तं न ते स्मरसि वक्रजटावरूथं कष्टोऽनिलो हरति लम्पट एष नीवीं रूपं तपोधनतपश्चरतां तपोघ्नं ह्येतत्तु केन तपसा भवतोपलब्धं चर्तुं तपोर्हसि मया सह मित्रमह्यं किं वा प्रसीदति स वै भवभावनो मे न त्वां त्यजामि दयितं द्विजदेव दत्तं यस्मिन्मनो दृगपि नो न वियाति लग्नं मां चारुशृङ्गिर्हसि नेतुमनुव्रतं ते चित्तं यतः प्रतिसरन्तु शिवाः सचिव्यः। श्रीशुक उवाच इति ललनानुनयाति विशारदो ग्राम्यवैदग्धया
परिभाषया तां विबुधवधूं विबुधमतिः अधिसभाजयामास। सा च ततस्तस्य वीरयूथपतेः बुद्धिशीलरूपवयश्रियौदार्येण पराक्षिप्तमनाः तेन सहायुतायुतपरिवत्सरोपलक्षणं कालं जम्बूद्वीपपतिना भौमस्वर्गभोगान् बुभुजे। तस्यामुहवा आत्मजान् स राजवर आग्नेध्रो नाभिकिंपुरुष हरिवर्ष इलावृतरम्यक हिरण्मय कुरुभद्राश्वकेतुमालसंज्ञान्नवपुत्रान् जनयत्। सा सूत्वाथ सुतान्नवानुवत्सरं गृह एवापहाय पूर्वचित्तिर्भूय एवायं देवमुपतस्थे। आग्नेध्रसुतास्ते मातुरनुग्रहात् औत्पत्तिकेनैव संहननबलोपेताः पित्रा विभक्ता आत्मतुल्यनामानि यथाभागं जम्बूद्वीपवर्षाणि बुभुजुः। आग्नेध्रो राजा तृप्तः कामानाम् अप्सरसमेवानुदिनमधिमन्यमानः तस्याः सलोकतां श्रुतिभिरवारुन्ध यत्र पितरो मादयन्ते। संपरेते पितरिणवभ्रातरो मेरुदुहितृः मेरुदेवीं प्रतिरूपामुग्रदंष्ट्रीं लतां रम्यां श्यामां नारीं भद्रां देवमीतिमिति संज्ञानवबुधवहन्ने। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे द्वितीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।